प्राचार्य महोदया, शिक्षक गण एवं मेरे प्रिय साथियों, आज हम कक्षा 7वीं के विद्यार्थी विशेष कार्यक्रम के अंतर्गत एक सुंदर संस्कृत गीत लेकर प्रस्तुत हुए हैं। जी हाँ, ये वही कथा है जिसमें एक भूखी प्यासी लोमड़ी अंगूरों को प्राप्त करने का प्रयास करती है, लेकिन अंत में जब वो इन्हें प्राप्त नहीं कर पाती है तो कहती है कि अंगूर खट्टे हैं। आज हम इसी कथा को एक संस्कृत के सुंदर गीति नाट्य के रूप में प्रस्तुत करने जा रहे हैं। एतस्य शीर्षकः आम्लं द्राक्षाफलम् अस्ति। आशा करते हैं आप सभी को पसंद आएगा। एकः शृंगायः एकः शृंगायः एकः शृंगायः वनं गच्छति एकः शृंगायः वनं गच्छति पिपासा तस्य बुभुक्षा पिपासा तस्य बुभुक्षा पिपासया बुभुक्षया वनं गच्छति पिपासया बुभुक्षया वनं गच्छति तत्र गच्छति किमपि न लभते तत्र गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते इतोपि गच्छति किमपि न लभते श्रान्तः जायते क्षीणः जायते तस्य श्रान्तः जायते क्षीणः जायते सः किं च करोति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति वामतः पश्यति दक्षिणतः पश्यति अग्रतः पश्यति पृष्ठतः पश्यति श्वेतः जायते त्रिशः जायते तस्य श्वेतः जायते त्रिशः जायते किं च पश्यति सः किं च पश्यति पश्यति द्राक्षालतां सः पश्यति द्राक्षाफलम् पश्यति द्राक्षालतां तस् पश्यति द्राक्षाफलम् उपरि उपरि लतासु दृष्टते न तत्परम् उपरि उपरि लतासु दृष्टते न तत्परम् अनुक्षणं तन्मुखे रसः जायते अनुक्षणं तन्मुखे रसः जायते सः किं च करोति एक बार उत्पदति द्विवारम् उत्पदति त्रिवारम् उत्पदति पुनः पुनः उत्पदति एक बार उत्पदति द्विवारम् उत्पदति त्रिवारम् उत्पदति पुनः पुनः उत्पदति श्वेतः जायते त्रिशः जायते तस्य श्वेतः जायते त्रिशः जायते सः किं कथयति आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् आम्लं द्राक्षाफलम् इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते इत्येवं कथयति सः पलायते। धन्यवाद।